ललिता अष्टोत्तरशतनामावलिम् ॐ रजताचलशृङ्गाग्रमध्यस्थायै नमः ॐ हिमाचलमहावंशपावनायै नमः ॐ शङ्करार्थाङ्गसौन्दर्यशरीरायै नमः ॐ लसन्मरकतस्वच्छविग्रहायै नमः ॐ महातिशयसौन्दर्यलावण्यायै नमः ॐ शशाङ्कशेखरप्राणवल्लभायै नमः ॐ सदा पञ्चदशात्मैक्यस्वरूपायै नमः ॐ वज्रमाणिक्यकटकिरीटायै नमः ॐ कस्तूरीतिलकोल्लासिनिटलायै नमः ॐ भस्मरेखाङ्कितलसन्मस्तकायै नमः ॐ विकचाम्भोरुहदळलोचनायै नमः ॐ शरच्चाम्पेयपुष्पाभनासिकायै नमः ॐ लसत्कञ्चन ताटङ्कयुगलाय नमः ॐ मणितर्पणसङ्काशकपोलाय नमः ॐ ताम्बूलपूरितस्मेरवदनाय नमः ॐ सुपक्वदाडिमीबीजरदनाय नमः ॐ कम्बुपोगसमच्छाय कन्दराय नमः ॐ स्थूलमुक्ताफलोदारसुहाराय नमः ॐ गिरीशबद्धमाङ्गल्यमङ्गलायै नमः ॐ पद्मपाशाङ्कुशलसत्कराब्जायै नमः ॐ पद्मकैरवमन्दारसुमालिन्यै नमः ॐ सुवर्णकुम्भयुग्माभसुकुचायै नमः ॐ रमणीयचतुर्बाहुसंयुक्तायै नमः ॐ कनकाङ्गदकेयूरभूषितायै नमः ॐ बृहत्सौवर्णसौन्दर्यवसनायै नमः ॐ बृहन्नितम्ब विलसज्जघनायै नमः ॐ सौभाग्यजातशृङ्गारमाध्यमायै नमः ॐ दिव्यभूषणसन्दोहरञ्जितायै नमः ॐ पारिजातगुणाधिक्यपदाब्जायै नमः ॐ सुपद्मरागसङ्काशचरणाय नमः ॐ कामकोटिमहापद्मपीठस्थायै नमः ॐ श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमः ॐ सचामरमावाणीविराजितायै नमः ॐ दाक्षिण्य कटाक्षायै नमः ॐ भूतालिङ्गनोद्भूत भूतालिङ्गनोद्भूतपुलकाङ्ग्यै नमः ॐ अनङ्गजनकापाङ्गवीक्षणाय नमः ॐ ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमः ॐ सेवितायै नमः ॐ लीलाकल्पितब्रह्माण्डमण्डलायै नमः ॐ अमृतादिमहाशक्तिसंवृताय नमः ॐ एकातपत्रसाम्राज्यदायिकायै नमः ॐ सनकादिसमाराध्यपादुकायै नमः ॐ देवर्षिभिस्तूयमानवैभवायै नमः ॐ कलशोद्भवदूर्वासपूजितायै नमः ॐ मत्तेभवक्त्र षड्वक्रवत्सलायै नमः ॐ चक्रराजमहायन्त्रमध्यवर्तिन्यै नमः ॐ चीतग्निकुण्डसम्भूतसुदेहायै नमः ॐ शशाकखण्डसंयुक्तमकुटाय नमः ॐ मत्तहंसवधूमन्दगमनाय नमः ॐ वन्दारुजनसन्दोहवन्दितायै नमः ॐ अन्तर्मुखजनानन्दफलदायै नमः ॐ पतिव्रताङ्गनाभीष्टफलदायै नमः ॐ अव्याजकरुणापूरपूरितायै नमः ॐ नितान्तसच्चिदानन्दसंयुक्तायै नमः ॐ सहस्रसूर्यसंयुक्तप्रकाशायै नमः ॐ रत्नचिन्तामणिगृहमध्यस्थायै नमः ॐ हानिवृद्धिगुणादिक्यरहितायै नमः ओम महापद्माटवी मध्य निवासा नम ओं जाग्रस्वसुषुप्ती साक्षीभूत नम ओं महापापौ पं विनाशि नम ओं दुष्टभीतिमहाजनाय नम ओं समस्तुज प्रेरकाय नम ओं समस्तृदोजनल नम ओं अनाहत महापदिरा नम ॐ वासितायै नमः ॐ पुनरावृत्तिरहितपुरस्थायै नमः ॐ वाणी गायत्री सावित्री सन्नुतायै नमः ॐ रमा भूमिसुताराध्यपदाब्जायै नमः ॐ लोपामुद्रार्जितश्रीमुच्चरणाय नमो नमः ॐ सहस्ररतिसौन्दर्यशरीराय नमः ॐ भावनामात्रसन्तुष्टहृदयाय नमो नमः ॐ सत्यसम्पूर्णविज्ञानसिद्धिदायै नमः ॐ श्रीलोचनकृतोल्लासफलदायै नमः ॐ श्रीसुधाब्धिमन् मणिद्वीप मध्यगाय नम ओं दक्षाधर साधगा श्रीनाथ साधगाथ सोदरीभूतशोभिताय नम ओं चंद्रशेखर भक्ताजनाय नम ओं सर्ोपाधि विर्मुत नम ओं नाम पारायणाभीष्टफलदा ना नम ओं सृष्टिस्थितिरोधान सकला नम ॐ श्री षोडशाक्षरीमन्त्रमध्यकायै नमः ॐ अनाद्यन्तस्वयंभूतदिव्यमूर्त्यै नमो नमः ॐ भक्तहंसपरिमुख्यवियोगायै नमः ॐ मातृमण्डलसंयुक्तलितायै नमो नमः ॐ भण्डदैत्यमहसत्त्वनाशनाय नमः ॐ क्रूरभण्डशिरच्छेदनिपुणाय नमः ॐ धात्रच्युतसुराधीशसुखदायै नमः ॐ चण्डमुण्डनिशुम्भादिखण्डनाय नमः ॐ रक्ताक्षरक्तजिह्वादिशिक्षणाय नमः ॐ महिषासुरदौर्पेर्यनिग्रहायै नमः ॐ अभ्रकेशमहोत्साहकारणायै नमः ॐ महेशयुक्तनटनतत्पदायै नमः ॐ ॐ निजभर्तृमुखाम्भोजचिन्तनाय नमः ॐ वृषभध्वजविज्ञानभावनाय नमः ॐ जन्ममृत्युचरारोगभञ्चनाय नमः ॐ विधेयमुक्तविज्ञानसिद्धिदायै नमः ॐ कामक्रोधादिषड्वर्गनाशनायै नमः ॐ राजराजार्चितपदसरोजाय नमः ॐ सर्ववेदान्तसंसिद्धसुतत्वाय नमः ॐ श्रीवीरभक्तविज्ञाननिधानायै नमः ॐ अशेषदुष्टदनुजसूदनायै नमः ॐ साक्षाच्ची मनोज्ञायै नमः ॐ हयमेधाग्रसम्पूज्य नमः ॐ दक्षप्रजापति सुतवेषाढ्यायै नमः ॐ सुमबाणेक्षुकोदण्डमण्डितायै नमः ॐ नित्ययौवनमाङ्गल्यमङ्गलाय नमः ॐ महादेवसमायुक्तशरीरायै नमः ॐ महादेवरतौत्सुक्य महादेव्यै नमो नमः इति ललिताष्टोत्तरशतनामावलिः